आज रामनवमी आज मी आपल्या समोर श्री राम रक्षा स्तोत्र सादर करते आहे श्री गणेशाय नमः अस्य श्री राम रक्षा स्तोत्र श्रीरामरक्षास्तोत्रमन्त्रस्य बुधकौशिक ऋषिः श्रीसीतारामचन्द्रो देवता अनुष्टुप्छन्दः सीताशक्तिः श्रीमत् हनुमानकीलकम् श्रीरामचन्द्रप्रीत्यर्थे जपे विनियोगः अथ ध्यानम् ध्यायेदाजानुबाहुम् धृतशरधनुषम् बद्धपद्मासनस्थम् पीतम् वासोवसानम् नवकमलदलस्पर्धिनेत्रम् प्रसन्नम् वामाङ्कारूढसीतामुखकमलमिलल्लोचनम् नीरदाभम् नानालङ्कारदीप्तम् ददतमुरुजटामण्डनम् रामचन्द्रम् इति ध्यानम् चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकम् अक्षरम् पुंसा महापातकनाशनम् ध्यात्वा नीलोत्पलशामम् रामं राजीवलोचनम् जानकी लक्ष्मणोपेतम् जटा मुकुटमण्डितम् सासीतूणधनुर्बाणम् पाणिम् नक्तम् चरान्तकम् स्वलीलया जगत्रातुम् आविर्भूतमजं विभुम् राम रक्षा पठेत् प्राज्ञः पाप अग्निं सर्वकामदाम शिरोमे राघवः पातु बालम् दशरथात्मजः कौसल्ययो दृशो पातु विश्वामित्रप्रियः श्रुति घ्राणम् पातु मखत्राता मुखं सौमित्रिवत्सलः जिंहाविद्यानिधिः पातु कण्ठं भरतवन्दिता स्कन्धो देव्यायुधः पातु भुजो भग्नेश कार्मुकः करो सीतापति पातु हृदयं जामदग्न्यजीत मद्यम् पातु खरद्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेशः कटी पातु सक्तिनी हनुमत्प्रभुः उरुगुत्तमः पातु रक्षः कुलविनाशकृत जानुनी सेतुकृत पातु जङ्गे दशमुखान्तकः पादौ श्रीदः पातु रामोऽखिलम् वपुः एतां रामबलोपेताम् रक्षाम्यः सुकृती पठेत् सच्चिरायुः सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योमचारिण छद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितम् रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैः च विन्दन्ति जगचैत्रेकमन्त्रेण रामनान्माभिरक्षितम् यः कण्ठे धारये तस्य करस्थाः सर्वसिद्धयः वज्रपञ्जरनामेदम् यो राम कवचम् स्मरेत् अव्याहताज्ञः सर्वत्र लभते जयमङ्गलम् आदिष्ट्वान्यथा स्वप्ने राम रक्षामि माम् हरः तथा लिखित्वा न प्रातः प्रबुद्धो बुधकौशिकः आरामः कल्पवृक्षाणाम् वीरामः सकलापदाम् अभिरामश्रीलोकाणाम् रामः श्रीमाणसनः प्रभुः तरुणोरूप सम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ चिरकृष्णाजिनाम्बरौ फलमूलाशिनौ दान्तौ पसौ ब्रह्मचारिणो पूत्रौ दशरथस्तैतो भ्रातरो रामलक्ष्मणौ शरण्यो सर्वसत्त्वानाम् श्रेष्ठो सर्वधनुष्यतां रक्षः कुलनिहन्तारो त्राये त्राणो रघुत्तमो आत्तसज्जधनुषा विशुस्पृशावक्षया शृङ्गणिशङ्गसङ्गिणौ रक्षणाय मम रामलक्ष्मणावग्रतः पथि सदैव गच्छताम् स नद्धः कवची खड्गी चापबाणादरो युवा गच्छन् मनोरथोऽस्माकम् रामः पातु स लक्ष्मणः रामो दाशरथीशूरो लक्ष्मणाञ्चुरो बली काकुस्थः पुरुषः पूर्णः कौसल्येव रगुत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकीवल्लभः श्रीमान् प्रमेयपराक्रमः इत्येतानी जपे नित्यं मद्भक्तः श्रद्धयान्वितः अश्वमेधादिकं पुण्यं स प्राप्नोति न संशयः रामम् दुर्वातलश्यामम् पद्माक्षं पीतवाससं स्तुवन्ति नामभिधिर्वैर्य न ते संसारिणो नरः रामं लक्ष्मणं पूर्वजं रघुवरं सीतापतिम् सुन्दरम् काकुत्स्थम् करुणार्णवम् गुणनिधिम् विप्रप्रियं धार्मिकम् राजेन्द्रं सत्यसंगं दशरथनयनम् श्यामलम् शान्तमूर्तिम् वन्दे लोकाभिरामं रघुकुलतिलकम् राघवम् रावणारिम् रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायः पतये नमः श्रीराम राम रघुनन्दनराम राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकरकश्य राम राम श्रीराम राम शरणं भव राम राम चरणौ मनसा स्मरामि चरणौ वचसा गृणामि श्रीरामचन्द्रचरणौ नमामि श्रीरामचन्द्रचरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्व मे रामचन्द्रो दयालु ज्ञान्यं जाने जानेनैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतो मारुतीयस्य तं वन्दे रघुनन्दनं लोकाभिरामम् रणरङ्गधीरम् राजीवनेत्रम् रघुवंशनाथम् कारुण्यरूपम् करुणाकरन्तम् श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमत्तां वरिष्ठं वातात्मजं वानरयूर्थमुख्यं श्रीरामदूतं शरणं प्रपद्ये भुजन्तं राम, राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदाम् लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। वर्जनं भव बीजानाम् अर्जनम् तर्जनं तर्जनम् यमदूतानां राम रामेति गर्जनं रामो राजमणिः सदा विजयते रामं रमेशम् भजे रामेणाभिहता निशाचरचमू रामाय तस्मै नमः रामान्नस्ति परायणम् परतरम् रामस्य दासोऽस्म्यहम् रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् श्री वरानने इति श्री बुधकौशिकऋषि विरचितम् क्षास्तोत्र संपूर्ण श्री राम स्री सीताराम चंद्रारपणस्तू आपल्याला जर ही पोस्ट आवडली असेल तर कमेंटमध्ये श्री स्वामी समर्थ लिहायला विसरू नका चॅनलला लाईक करा शेअर करा आणि सबस्क्राईब जरूर करा